वृषारूढाय भीमाय व्याघ्रचर्मम्बराय च पशूना पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथ्येशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय त्रिनेत्राय त्रिशूलधर मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय भीमाय शान्ताय शिवाय मङ्गलम् शिवाय शान्तरूपाय शङ्कराय नमो नमः महादेवाय देवाय नमः शिवाय मङ्गलम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथ्येशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय त्रिनेत्राय त्रिशूलधर मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय भीमाय शान्ताय शिवाय मङ्गलम् शिवाय शान्तरूपाय शङ्कराय नमो नमः महादेवाय देवाय नमः शिवाय मङ्गलम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथ्येशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय त्रिनेत्राय त्रिशूलधर मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय भीमाय शान्ताय शिवाय मङ्गलम् शिवाय शान्तरूपाय शङ्कराय नमो नमः महादेवाय देवाय नमः शिवाय मङ्गलम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम्
वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमन्थेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय त्रिनेत्राय त्रिशूलधर मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय भीमाय शान्ताय शिवाय मङ्गलम् शिवाय शान्तरूपाय शङ्कराय नमो नमः महादेवाय देवाय नमः शिवाय मङ्गलम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमन्थेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय त्रिनेत्राय त्रिशूलधर मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय भीमाय शान्ताय शिवाय मङ्गलम् शिवाय शान्तरूपाय शङ्कराय नमो नमः महादेवाय देवाय नमः शिवाय मङ्गलम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमन्थेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय त्रिनेत्राय त्रिशूलधर मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय भीमाय शान्ताय शिवाय मङ्गलम् शिवाय शान्तरूपाय शङ्कराय नमो नमः महादेवाय देवाय नमः शिवाय मङ्गलम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम्
वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमन्तेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय त्रिनेत्राय त्रिशूलधर मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय भीमाय शान्ताय शिवाय मङ्गलम् शिवाय शान्तरूपाय शङ्कराय नमो नमः महादेवाय देवाय नमः शिवाय मङ्गलम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्नि